औदुम्बरपादुकास्तोत्रम् वन्दे वाङ्मनसातीतं निर्गुणं सगुणं गुरुं दत्तमात्रेयमानन्दकन्दं भक्तेष्टपूरकम् नमामि सततं दत्तं औदुम्बरनिवासिनं यतीन्द्ररूपं च सदा निजानन्दप्रबोधनम् कृष्णाय दग्रे भुवनेशानि विद्यानिधिस्तथा औदुम्बराः कल्पवृक्षाः सर्वतः सुखदाः सदा भक्तवृन्दान् दर्शनतः पुरुषार्थ चतुष्टयम् ददाति भगवान् भूमा सच्चिदानन्द विग्रहः जागर्ति गुप्तरूपेण गोप्ताध्यानसमाधितः ब्रह्मवृन्दं ब्रह्मसुखं ददाति समदृष्टितः कृष्णातृष्णाहरा यत्र सुखदा भुवनेश्वरी यत्र मोक्षदरां दत्त पादुका तान् नमाम्यहम् पादुकारूपी यतिरान् नरसिंह सरस्वती राजदे राजराजश्री दत्तश्रीपादवल्लभः नमामि गुरुमूर्तिं तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् करवीरस्थविदुषमूढपुत्रं विनिन्दितं छिन्नजिह्वं बुधं चक्रे तद्वन्मयि कृपां कुरु तद्वन्मयि कृपां कुरु तद्वन्मयि कृपां कुरु श्री परमहंस परिव्राजकाचार्य श्री वासुदेवानंद सरस्वती विरचितम् औदुम्बर पादुका स्तोत्रम् संपूर्णम्।